अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्गीताभाष्यतात्पर्यचन्द्रिकायां द्वितीये अध्याये 11 श्लोकः। तत्र भाष्यस्य इदञ्च युद्धम् इत्यादि वाक्यस्य अनुसन्धानम्। शोकस्तु सिद्धः प्रज्ञा तु वादमात्रस्था इति भावः इत्युक्तम्। तस्य अर्जुनस्य शोकः तु वर्तते, परन्तु प्रज्ञावादः केवलं वचनमात्रस्थः। प्रज्ञया ऊहापोहबुद्ध्या उपपाद्यमानः यः वादः वर्तते, देहात्म भेदज्ञानवादिना उच्यमानः एषः वादः। सः वादमात्रस्थः नाम वचनमात्रस्थः, केवलं वक्तुमेव वर्तते, परन्तु तद्विषये स्फुटप्रतिपत्तिः इदमित्थत्वेन रूपेण अवधारणरूपेण स्थूणादिखलन्यायेन नास्ति। अतः एतस्य कृते देहातिरिक्त आत्मस्वभाव विषयक याथात्म्यज्ञानम् अपेक्षितम्। देहातिरिक्त आत्मस्वभावज्ञानमेव न एतादृश देहातिरिक्त आत्मनः स्वभावज्ञानं कर्मणा नित्यनैमित्तिक प्रायश्चित्तादि स्व आश्रम वर्णोचित कर्मणा एव भवति। अतः तत्कर्म तत्कृते उपायभूतम्। इमं देहम् आत्मापेक्षया सर्वथा अतिरिक्तम् इत्येवं रूपेण विज्ञाय देहस्वभावः आत्मस्वभावः आत्मनि अपि परमात्मस्वभावः इत्यादयः अनेन विविच्य ज्ञातव्याः एव। तदानीमेव स्फुटा प्रतिपत्तिः भवति। तादृशस्फुटप्रतिपत्त्यर्थं देहातिरिक्त आत्मस्वभावविषयक यथार्थज्ञानं प्रति किम् उपायः, साधनं किम् इति चेत् स्व आश्रमोचित वर्णोचित कर्मानुष्ठानं स एव उपायः। तद्विना अन्यः मार्गः नास्ति। तदपि कर्म फलाभिसन्धिरहितत्वेन रूपेण भवेत्। अतः स्पष्टम् उपपादयन्ति आचार्याः भाष्ये, तस्याप्युपायभूतं युद्धादिकं धर्मञ्च। तस्य उपायं किम् इति चेत् युद्धादिकं धर्मः। तत्त्वत्कृते वर्णोचितम् आश्रमोचितं च धर्मः धर्मरूपेण विद्यमानं कर्म युद्धम्। तच्च युद्धं फलापेक्षया विक्रियमाणं न भवेत्। अतः स्पष्टयन्ति अग्रे, इदञ्च युद्धं धर्मभूतं युद्धम् उपायभूतं युद्धम्। फलाभिसन्धिरहित आत्मयाथात्म्य अवाप्त्युपायभूतम्। आत्मयाथात्म्यं यद्वर्तते खलु तत्कृते उपायभूतमिदम्। फलाभिसन्धिरहितं भवति चेत् अन्यथा तु न। अतः तदर्थं तत्र उपपादयन्ति वेदान्तदेशिकाः, शोकस्तु सिद्धः प्रज्ञा तु वादमात्रस्था। अतः देहस्वभावः कः, आत्मा कथं देहातिरिक्तः नित्यश्च, कथंच अनयोः अशोच्यत्वं
देहः कः, आत्मा कः, देहस्य स्वभावः कः, आत्मनः स्वभावः कः, देहात्मनोः कथं भेदः, कथञ्च देहः आत्मा च शोकस्थानं न भवति, अशोच्यत्वं कथं, कथञ्च स्व आश्रमोचितं वर्णोचितं च इदं युद्धं घोरं युद्धं, घोरं युद्धादिकम् आदिशब्देन अन्यत् सर्वमुक्तं। तत् आत्म याथात्म्यज्ञानप्राप्त्युपायभूतं कथं भवति, युद्धादिकम् आत्मप्राप्त्युपायभूतं कथम् इत्याशङ्क्य तदज्ञानविषयतया उक्तं त्रयम् तदज्ञानविषयतया उक्तं त्रयं बुद्धिस्थक्रमेण विवृणोति, इदञ्च युद्धम् आत्मा देहादिक्तः कथम्, अनयोः अशोच्यत्वं कथं, घोरं युद्धादिकं कथं भवति इति एतत्त्रयविषयकं बुद्धिस्थं क्रमेण एतस्य कृते अवबुद्धं भवेत्। बुद्धिस्थक्रमेण विवृणोति, इदञ्च युद्धं फलाभिसन्धिरहितम् आत्मयाथात्म्य अवाप्त्युपायभूतम्। फलाभिसन्धिरहितमिदं युद्धादिकम् आत्मयाथात्म्यज्ञान अवाप्तौ उपायः भवति, साधनं भवति। अतः स्ववर्णोचितम् आश्रमोचितं च कर्म यद्वर्तते, यस्य कृते यद्वर्तते तत्कर्म तत्कृते आत्मयाथात्म्यज्ञान अवाप्तौ उपायः भवति, साधनं भवति। फलाभिसन्धिरहितं चेत् इदमेव युद्धं बुद्धिविशेषसंस्कृतत्वात् आत्मयाथात्म्यप्राप्तिकरम्। इदमेव युद्धं, घोरं युद्धम्। इदं घोरं युद्धं बुद्धिविशेषेण संस्कृतं भवति चेत्, नित्यनैमित्तिकप्रायश्चित्तादिकं सन्ध्यावन्दनादिकं वैश्वदेवादिकं स्नानाङ्गदेवपितृतर्पणादिकम् औपासनादिकं निखिलमपि यत् आश्रमोचितं वर्णोचितं कर्म वर्तते तत् बुद्धिस्थविशेषेण संस्कृतं भवति चेत् आत्मप्राप्त्युपायं भवति। बुद्धिस्थविशेषसंस्कारेण संस्कृतं न भवति चेत् तत्कर्म आत्मप्राप्त्युपायं न भवति। प्रत्युत फलान्तर अवाप्तौ, स्वर्गादि अवाप्तौ, अग्निहोत्रादिकं दर्शपूर्णमासादिकं यद्यपि इंद्रादिलोक अवाप्तौ साधनं कदा यदा बुद्धिविशेष संस्कृतं न भवति तदा बुद्धिविशेष संस्कृतं भवति चेत् तदानीं तत् आत्मयाथात्म्यावाप्तौ उपायभूतं भवति, प्राप्तिकरं भवति। उपायभूतम् इत्यत्र पश्यन्तु, आत्म अवाप्त्युपायभूतम् इत्यत्र क्ष्विप्रत्यया प्रयोगात् अयमेवास्य स्वभावः। उपायभूतमिव भवति इति वा उपायी भवति, उपायी नाम क्ष्विप्रत्यय प्रयोगे किं भवति, अनुपायम् उपायवत् भवति इत्यर्थो भवति। एवं तु न कृतं, क्ष्विप्रत्यय प्रयोगः न कृतः, अतः सः तस्य स्वभावः कस्य नित्यनैमित्तिकप्रायश्चित्तादिकं यत् आश्रमोचितं वर्णोचितं कर्म वर्तते तस्य अयमेव स्वभावः। कः स्वभावः? आत्मप्राप्त्युपायता एव, आत्मप्राप्त्युपायता एव तस्य स्वभावः। आत्मयाथात्म्यावाप्त्युपायता एव तस्य स्वभावः। तदेव तत् करोति। कदा?
फलाभिसन्धिरहितं नाम बुद्धिविशेषसंस्कृतं भवति चेत्, अतः बुद्धिविशेषसंस्कृतं कर्म कदापि आत्मा अवाप्त्युपाय साधनं विना अन्यत् न भवति। नाम आत्मावाप्त्य आत्मयाथात्म्यज्ञान अवाप्तावेव साधनं भवति। उपायभूतमित्यत्र च्विप्रत्यय अप्रयोगात् अयमेव अस्य स्वभावः। धर्मरूपेण उपायीभूतः इति नोक्तः, उपायभूतः इत्येव उक्तः। उपायीभूतः इति च्विप्रत्ययो भवति चेत् एवं भवति इत्यभिप्रायः। फलान्तर अभिसन्धिना तु प्रतिबध्यत इति भावः। यदा फलान्तर अभिसन्धिः भवति नाम बुद्धिविशेषसंस्कृतं न भवति कर्म, तदानीं तु तत् प्रतिबन्धकं भवति। कुत्र? आत्मावाप्त्यौ साधनं न भवति। कर्मणि ज्ञानं कथम् इत्येवं रूपेण केचन पूर्वपक्षिणः विशिष्ट विविधबुद्ध्या नाम प्रश्नादिकं कुर्वन्ति। बुद्धिविशेषसंस्कारः तत्र कर्मणि अपेक्षितः इत्याकारकं विषयम् अजानन्तः एवं रूपेण उपपादनं कुर्वन्ति। स्वामी वेदान्तदेशिकानां भाष्यादिकम् अवलोकयन्ति चेत् तेषां कृते स्वतः एव समाधानं भवति। कर्मणि अपि आकाङ्क्षा वर्तते, तत् ज्ञानवान् कर्मणि अपि बुद्धिविशेषसंस्कारः अपेक्षितः, अतः बुद्धियोगः तत्रापि अपेक्षितः। कथं बुद्धियोगः इत्येवं रूपेण प्रश्नं कुर्वन्ति। कर्म इत्याकारकं बुद्धेः प्राक्तनम् इत्येवं रूपेण विविच्य ये परं चिन्तयन्ति तेषां कृते एतादृशः क्लेशः अथवा भ्रमः। कर्मणि अपि ज्ञानमपेक्षितं, फलाभिसन्धिरहितत्वरूपकर्म ज्ञानम् अपेक्षितं, नाम बुद्धिविशेषेण संस्कृतमेव कर्म अनुष्ठेयम् इति यावता न जानन्ति तावता भगवद्भाष्यकाराणाम् आचार्याणां रामानुजाचार्याणाम् उपपादनप्रक्रियायां तेषां रतिः एव न भवति। अतः भिन्नभिन्नरीत्या आक्षेपादिकं कुर्वन्ति। एकः नवीनः आङ्ग्लभाषायां तत्र यूट्यूब् मध्ये अन्यथा उपपादनं करोति, तेन कोऽपि लाभो नास्ति। सः अजानन् वदति इति तु स्फुटरूपेण ज्ञायते। भाष्याद्यवलोकनं न भवति, आपाततः अवलोकनं भवति खलु, तेन एतादृशः क्लेशः। अस्तु, चिन्ता नास्ति अस्मत्कृते। आत्मा हि उपायभूतमित्यत्र च्विप्रत्यय अप्रयोगात् अयमेवास्य स्वभावः। फलान्तर अभिसन्धिना तु प्रतिबध्यते इति भावः। आत्मा हि इति हि शब्देन न जायते इत्यादि श्रुति प्रसिद्धं द्योतयति। आत्मा हि न जन्माधीन स्वभावः न मरणाधीन विनाशश्च। आत्मा हि यतः आत्मा येन कारणेन, आत्मा इत्यर्थः येन कारणेन इत्येतत् कोऽर्थः? आत्मनः एवं स्वभावः इत्येवं रूपेण उपपाद्यमानः वर्तते खलु। न जायते म्रियते वा विपश्चित् नायं कुतश्चिन्न बभूव कश्चित्। अजः नित्यः शाश्वतः अयं पुराणः न हन्यते, शरीरे हन्यमाने सत्यपि आत्मा न हन्यते, न हन्यते हन्यमाने शरीरे। आत्मनो देहसंयोगवियोगलक्षणजन्ममरणसद्भावेऽपि नोत्पत्तिविनाशरूपे जन्ममरणे इत्यभिप्रायेण आह। आत्मनः विनाशः चेत् कः? देहवियोगः। आत्मनः उत्पत्तिः चेत् कः? देहसंयोगः। यदा अयमात्मा देहेन संयुक्तो भवति तदानीम् आत्मा जायते, देहेन वियुक्तो भवति तदानीम् आत्मा मृतो भवति इत्येव अभिप्रायः। वस्तुतः तस्य कृते तो
मरणम् इत्येवं रूपेण वा उत्पत्तिः इत्येवं रूपेण वा नास्ति। जन्ममरणे उत्पत्तिविनाशरूपे यथा घटपटादीनां कृते भवति तत्तादृश उत्पत्तिविनाशरूपे जन्ममरणे तत्कृते न भवतः। अतः स्पष्टयन्ति जन्माधीनसद्भावः न मरणाधीनविनाशश्च न। तस्य इति देहस्त्विति अग्रे देहस्तु अचेतनः परिणामस्वभावः। देहः अचेतनः परिणामस्वभावः। देहस्तु इति तु इति आत्मापेक्षया एतस्मिन् भेदोऽस्ति। हि शब्दः हाँ हि शब्दः तत्र तु शब्दः तु शब्दः आत्मापेक्षया वैलक्षण्यं देहे विद्यमानं प्रत्यक्षसिद्धं दर्शयति। आत्मा तु आत्मनि तु इत्यर्थः। अत्र कोऽर्थः आत्मनि तु प्रत्यक्षसिद्धम् अस्मत्कृते तदपेक्षया विरुद्धं लक्षणम् अस्मिन् दृश्यते एव इति तत् स्पष्टयति। आत्मा तु अचेतनः परिणामस्वरूपः नाम तस्य कृते नाशोऽस्ति। यद् देहस्य कृते नाशोऽस्ति देहस्य कृते उत्पत्तिरस्ति। नाम जन्मादीनसद्भावोऽस्ति मरणादीन विनाशः अपि वर्तते। तस्य उत्पत्तिविनाशसंयोगः स्वाभाविकः। देहस्य कृते सः स्वाभाविकः। अतः अनयोः द्वयोः वैलक्षण्यम् इत्यभिप्रायः। देहत्वेन उपचयात्मकत्वात् अचेतनत्वाच्च घटादिवत् परिणामस्वभावः इत्यर्थः। देहत्वेन किं नाम देहः उपचयापचयविशिष्टः देहः। उपचयो भवति देहे अतः अपचयोपि भवति क्षीणभावः अपि भवति। अतः अयम् उपचयात्मकत्वात् अचेतनत्वाच्च अदम् अचेतनः अतः घटादिवत् एतस्मिन् परिणामविशेषः भवति। नाम बाल्ययौवन वार्धक्यादि परिणामविशेषः अस्माभिः घटादिवत् आलोक्यते इत्यभिप्रायः इति। घटादिवत् परिणामस्वभावः अयं सो अतः सोऽपि न शोकस्थानम्। एतस्मिन् परिणामः स्वभावः तस्मिन् अपरिणामः स्वभावः। अतः अनयोः द्वयोः विषये अस्माभिः शोकः न कार्यः। अतः उभयमपि शोकस्थानं न भवितुमर्हति। किमर्थम् अशोच्यविषये शोकः धार्यते त्वया इत्येवं रूपेण तस्य प्रष्टुः श्रीकृष्णस्य अभिप्रायः इति। अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पंडिताः। प्रथमं तावत् आत्मनां स्वभावं शृणु। इदानीमेव अध्यात्मशास्त्रस्य आरम्भः। आत्मनां स्वभावं प्रथमं शृणु। देहस्वभावस्तु त्वत्कृते तु प्रत्यक्षसिद्धः एव। अतः तद्विषयेपि वदामः उपपादयामः। परन्तु तदपेक्षया सर्वप्रथमं तु आत्मनः स्वभावः कोऽस्ति इति तच्छृणु। न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। अहं तत्र भाष्यम् अहं सर्वेश्वरस्तावत् अतः वर्तमानात् पूर्वस्मिन् अनादौ काले न आसम् अपि तु आसम्। त्वन्मुखाश्च एते ईशितव्याः क्षेत्रज्ञाः न नासन् अपि तु आसन्। अहञ्च यूयञ्च सर्वे वयम् अतः परम् अस्मादनन्तरे काले न चैव न भविष्यामः अपि तु भविष्याम एव।
यथा अहं सर्वेश्वरः परमात्मा नित्यः इति नात्र संशयः तथैव भवन्तः क्षेत्रज्ञाः आत्मानोऽपि नित्याः एव इति मन्तव्याः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः अहं यत् अहं तु न आसम् इति न आसम् इति न इति चेत् आसम् इत्यर्थः अहम् इत्यनेन सः परमात्मा श्रीकृष्णः स्वां वक्ति अहं तु सर्वस्य ईशः अहमिति कथनेनैव सः परमपुरुषः स्वस्य एकस्य एव सर्वथा सर्वेषाम् ईशितृत्वेन रूपेण विद्यमानस्वभावं स्फुटयति किञ्च एतस्य विषये अनादिरूपेण विद्यमानः परमपुरुषः इत्येतस्य विषये संशयो नास्ति अहं तु सर्वेश्वरस्तावदेव चेत् एतद्विषये तु भवत्कृते ज्ञानं वर्तते एव अहं तु परमात्मा अतः परमात्मा तु आसीदेव अन्यथा जगति वयं तु न भवामः अतः आदिकारणरूपेण अहं सर्वेश्वरस्तावत् न आसम् इति न आसम् इत्यत्र न तु आसम् इति तु न इति शब्दस्यापि योजना अभी तो आसम् न एतेपि इमे जनाधिपाः न आसन् इति तु न इति न इत्यर्थः केवलम् एते जनाधिपाः इति न त्वमपि त्वम् एते जनाधिपाः अपि न आसन् इति तु न अपि तु आसन्नेव त्वन्मुखाश्च त्वं जनाधिपाः इत्युक्तत्वात् त्वन्मुखाश्च इमे जनाधिपाः त्वदारभ्य त्वाम् आरभ्य सर्वेपि इमे चेतनाः न आसन् इति तु न अपि तु आसन्नेव अग्रेपि वयं एतत् शरीरवियोगेन निर्गच्छामः इति विचिन्त्य वयं मृताः भवामः इति तु न भविष्यति अपि वयं भविष्यामः एव सर्वे वयम् इत्युक्तत्वात् त्वं त्वन्मुखाः जनाधिपाः अहम् इत्यारभ्य वयं सर्वेपि न भविष्यामः इति तु अतः परं न भविष्यामः इति तु न अहञ्च यूयं सर्वे वयं अतः परम् अस्मात् परम् एतज्जन्मानन्तरम् इत्यर्थः युद्धानन्तरम् अथवा राज्यसुखभोगानन्तरं न भविष्यामः इति तु न तदनन्तरकाले न चैव न भविष्यामः अपि तु भविष्याम एव भाष्यं कियत् स्फुटं श्लोकस्य भावार्थम् अवगमयति इति पश्यतु न भविष्यामः श्लोकस्य भावः अभूत् इदानीं पूर्णरूपेण तस्य अर्थम् उपपादयति यथा अहं परमात्मा नित्यः तथा भवन्तः अपि सर्वे त्वन्मुखाः भवन्तः सर्वेपि नित्याः एव इत्यभिप्रायः यथा परमात्मा अहं नित्यः अहं तु जातु नित्यः इति तु भवान् अपि जानाति अतः अहं यथा नित्यः तथा भवन्तः अपि नाम मन्नित्यत्वे भवत्कृते संशयो नास्ति परन्तु त्वन्नित्यत्वे त्वत्कृते संशयो वर्तते
अतएव भवान् चिन्तयति अहं मृतो भवामि, मदीयाः मृताः भवन्ति, पौत्राः सर्वेपि मृताः भवन्ति इत्येवं रूपेण चिन्तयति। अतः तवापि मरणं नास्ति, त्वन्मुखानाञ्च एतेषां सर्वेषां पुत्रपौत्रादीनामपि मरणं न भवति, नाशः न भवति। यतोहि नाशो आत्मनः भवितुं नार्हति। नाशस्तु केवलं देहस्यैव, देहस्तु तस्य परिणामः स्वभावः, आत्मा तु तस्य परिणामः कथमपि न भवितुमर्हति। स तु नित्यः एव, अविनाशी तु तद्विद्धि इति स्पष्टयति। तथैव भवन्तः क्षेत्रज्ञाः आत्मानोऽपि नित्या एव इति मन्तव्याः इति। आत्मनः अयं स्वभावः, नित्यत्वं स्वभावः, अविनाशित्वं स्वभावः इति उपपादयति। तत्र तात्पर्यचन्द्रिकायां भाष्यं वर्तते, दीर्घरूपेण भाष्यं वर्तते। अस्तु, तात्पर्यचन्द्रिकायाम् एतावद्भागस्य अनुसन्धानं कृत्वा अग्रे सरामः। यथा अत्र ग्रन्थे उपपादनं कृतं तथैव गच्छामः। अन्यथा भाष्यस्यैव अनुसन्धानं चेत् पूर्णरूपेण इतोपि अग्रे वर्गचतुष्टयं वर्गपञ्चकं भवति, अनन्तरमेव एतस्य अनुसन्धानमिति भवति। यदि तथैव इच्छा तथैव कुर्मः। इदमेव सौकर्याय भवति। किन्तु तत्र पङ्क्तिं पश्यामश्चेत् तत्र व्याख्यानं वेदान्तेषु कैः कृतम् इति अवगन्तुमपि शक्यते एव। तत्र श्रीमद्वेदान्तदेशिकानां तात्पर्यचन्द्रिका। एवमुपायोपेयनिर्वर्त्य स्वभावानभिज्ञं प्रति तृतयोपदेशाय बुभुत्सोत्पादिता अथ पारलौकिकफल उपायानुष्ठानाधिकारित्वाय देहातिरिक्तत्वेन अवश्यं ज्ञातव्यं पुरुषार्थतया उपेयमात्मानं तत्प्राप्तीच्छामुखेन तदुपायेच्छाजननाय प्रथममेव उपदिशतीत्यभिप्रायेण आह प्रथममिति। प्रथमं तावत् आत्मनां स्वभावं शृणु इति भाष्यकारस्य वचनम्। उपाय उपेय निर्वर्त्य स्वभाव अनभिज्ञं प्रति। उपायज्ञानम् उपेयज्ञानं किम् अस्माभिः प्राप्तव्यं, किं केन अस्माभिः तत् प्राप्तव्यम्। एतत् उपायस्यापि अभिज्ञता तस्मिन् नास्ति, उपेयविषयेपि अभिज्ञता नास्ति। उपायः स्ववर्णाश्रमोचितं कर्म अथवा याथात्म्यज्ञानं, तत्कृते तो याथात्म्यज्ञानस्य कृते तो उपायरूपेण विद्यमानं तो वर्णाश्रमोचितं कर्म, तदपि बुद्धिविशेषसंस्कारसंस्कृतम्। उपेयस्तु सः अनादिकारणरूपेण विद्यमानः आदिकारणरूपेण विद्यमानः परमपुरुषः परमात्मा सर्वेश्वरः। एवं निवर्त्यज्ञानं निवर्त्यस्वभावः, उपायस्य स्वभावः एषः इति ज्ञेयः, उपेयस्य स्वभावः एषः इति ज्ञेयः। नाम आत्मतत्त्वस्वभावः अपेक्षितः, परमात्मतत्त्वस्वभावः ज्ञेयः। एवं आत्मतत्त्वस्वभावः जीवात्मतत्त्वस्वभावः ज्ञेयः। अनेन जीवात्मना
एतादृश उपाये अनुष्ठिते सति उपेयः सः परमपुरुषः निवर्त्य प्राप्यो भवति इति तु ज्ञेयम्। निवर्तनस्य प्राप्तम् इति। अतः उपाय उपेय निवर्त्य स्वभाव अनभिज्ञं प्रति तत्त्रितयमपि उपदेष्टव्यम्। उपायमपि उपदेष्टव्यम्, उपेयमपि उपदेष्टव्यं, निवर्त्यमपि किमस्ति इति तदपि उपदेष्टव्यम्। तदर्थं पूर्वं तु अनेन तत्कृते बोद्धुम् इच्छा उत्पादिता, बुभुत्सा। यावत्पर्यन्तं बुभुत्सा न भवति तावत्पर्यन्तम् उपदेशः क्रियते चेदपि व्यर्थाय कल्पते। अतः प्रथमं बुभुत्सा उत्पादिता, बोद्धुमिच्छा वर्तते इति स्फुटम् अवगतम्। अतः आत्मनः स्वभावः कः इति सर्वप्रथमम् उपदेष्टुं प्रवृत्तो भवति। पारलौकिकफलाय अनुष्ठानाधिकारित्वाय देहातिरिक्तत्वेन अवश्यं ज्ञातव्यं। पुरुषार्थतया उपेयमात्मानं तत्प्राप्ति इच्छामुखेन तदुपाय इच्छा जननाय। फलं तु सामान्यं नास्ति। लौकिकं फलं चेत् राज्यसुखादिकं, तदर्थं तु इदं युद्धादिकम् इत्येवं रूपेण भवति चेत् तदानीं एतत् कथं कर्तुं शक्यते, अनेन को लाभः इति चिन्तयितुं शक्यते। परन्तु अत्र प्राप्यमाणं सुखं तु सामान्यं सुखं न, लौकिकं सुखं न, पारलौकिकं सुखं। पारलौकिकं सुखमिति चेत् नित्यं सुखं, मोक्षरूपं सुखं, परमपुरुषस्य नित्यकैङ्कर्यावाप्तिरूपं सुखं पारलौकिकं सुखम्। अतः पारलौकिकसुखं यद्वर्तते, फलं यद्वर्तते, तस्य उपायः इदं स्ववर्णाश्रमोचितं घोरं युद्धं। तत्र त्वत्कृते अधिकारः वर्तते, त्वं तस्य अधिकारी इति तस्मिन् तस्य अधिकारित्वं स्फुटम् अवगमयितव्यम्। अधिकारित्वाय तादृश अधिकारः कदा ज्ञायते? अयं देहः अन्यः, आत्मा अन्यः इत्येवं रूपेण अवगच्छति चेत्, नाम देहात्मनोः भेदज्ञानं स्फुटरूपेण भवेत्। देहातिरिक्तत्वेन अवश्यम् आत्मानं ज्ञातव्यं। यदि केवलं राज्यसुखभोगः एव अत्र फलरूपेण विचिन्तितः लौकिकसुखविशेषः, तदानीं तु देहातिरिक्त आत्मस्वभावज्ञानस्य अपेक्षा नास्ति। परन्तु इदं स्ववर्णाश्रमोचितं युद्धादिकं पारलौकिकसुखप्राप्तौ साधनं भवति। तत्र तव अधिकारः वर्तते, त्वमधिकारी। तदर्थं तु त्वया देहातिरिक्तत्वेन रूपेण अस्य आत्मनः ज्ञानम् अवश्यमेव अवाप्तव्यं, ज्ञातव्यं। पुरुषार्थतया च देहातिरिक्त आत्मत्वेन अवगत्य पारलौकिकं सुखं किं प्राप्नोति? पुरुषार्थत्वेन रूपेण उपेयम् आत्मानं परमात्मानम् अन्तर्यामिणं परमपुरुषम् अधिगच्छति। यत् उपेयमात्मानम् अवगच्छति, तस्य प्राप्तौ इच्छापि भवेत्। न इच्छति तर्हि मोक्षं कथं प्राप्नोति? यदि लौकिकम् उपनेत्रादिकमपि अवाप्तौ इच्छा भवति तर्हि एव सः प्राप्तुं शक्नोति। अपेक्षितं तत् इत्येवं रूपेण विचिन्त्य गृहे एव तिष्ठति तर्हि उपनेत्रमपि तत्कृते न लभ्यते। तदर्थं तु इच्छापेक्षिता, जागृता भवेत्, मोक्ष इच्छापि भवेत्। अतः मोक्षेच्छा एतत्कृते भवति चेदेव पारलौकिकसुखविषयेन सः जागृतो भूत्वा अस्माभिः एतदेव अवगन्तव्यम् इति स्फुटरूपेण विज्ञाय
सः इच्छति चेदेव तदवाप्तुं शक्नोति ज्ञातुं शक्नोति अतः तदिच्छामुखेन तत्प्राप्ति इच्छामुखेन परमपुरुष अवाप्ति इच्छामुखेन तदुपायः धर्मः युद्धम् आश्रमोचितं तत्रापि उपायज्ञानं भवेत् उपायज्ञानमपि भवेत् उपायप्राप्तौ उपाय अनुष्ठाने इच्छापि भवेत् अन्यथा उपायरूपेण नित्यनैमित्तिकप्रायश्चित्तादिकं न अनुतिष्ठन्ति इदानीम् एतादृशी एव स्थितिः तस्य विषये उपायज्ञानमेव नास्ति उपायज्ञानम् अवाप्तं चेदपि तत्करणे इच्छा नास्ति सः नित्यज्ञान अवाप्तौ परमपुरुष अवाप्तौ उपायः इत्येवं रूपेण स्फुटरूपेण प्रतिपत्तिरस्ति तदवाप्तौ इच्छा अस्ति तर्हि तत्साधनेपि इच्छा भवत्येव अतः तत्साधनरूप उपाये इच्छा जननाय तत्रापि इच्छा भवेत् खलु साधनरूप युद्धे इच्छा भवेत् त्वं युद्धम् इच्छति चेदेव देहातिरिक्तम् आत्मानं त्वम् अवगन्तुं शक्नोति भवान् अवगन्तुं शक्नोति अन्यथा त्वया मोक्षः एव अवाप्तुं न शक्यते इति प्रथमं तस्य उपायज्ञानम् अवाप्तव्यं खलु अतः तदुपायज्ञान उपाय इच्छा जननाय प्रथममेव किमुपदिशति आत्मनः स्वभावम् उपदिशति आत्मा कः आत्मनः सः कः स्वभावः चेत् एषः आत्मा नित्यः परमात्मापि नित्यः जीवात्मानः अपि नित्याः इति यत् पूर्वम् उपपादितं तस्य नित्यत्वम् अस्य एतस्य कृते दृढयति स्पष्टयति हे अर्जुन अहमपि नित्यः त्वमपि नित्यः त्वन्मुखाः इमे जनाधिपाः अपि सर्वे ये राजानः जनाधिपाः चेत् राजानः सर्वे राजानः एव खलु तत्र वर्तन्ते द्रुपदो द्रौपदेयाश्च सर्वे एव महारथाः इत्येवं रूपेण उक्तत्वात् सर्वे इमे जनाधिपाः अपि नित्याः एव कस्यापि नाशो न भवति केवलं देहात् आत्मनो वियोगो भवति यतोहि आत्मनां नित्यत्वं स्वभावः देहानां परिणामः स्वभावः अतः एतस्य सर्वप्रथमम् आत्मनां नित्यत्वं दृढम् उपपादनीयम् अतः तदुपपादयति न त्वेवाहम् इत्यादिना अतः तदर्थं प्रथमं तावत् आत्मनां नित्यत्वं स्वभावं त्वं शृणु शृणु इत्यनेन प्रकृतश्लोकस्य इत्यादि अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः।